श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः प्रभाव्याख्या। अत्र इतः पूर्वं मीमांसक वेदान्ति सांख्य योगिनां शब्दविषये कः अभिप्रायः इति प्रकृतम् अस्माभिः। शब्दानां नित्यत्वम् एते सङ्गिरन्ते इति आरब्धम्। तत्र शब्दः एकः एव नित्यः एव इति इतः पूर्वं साधितं। शब्दशब्देन वर्णः स्वीक्रियते। तत्र वर्णाः गौः इत्यत्र वर्णाः सन्ति, वर्णाः एव शब्दः इति तादृशरीत्या प्रतिपादनं कृतं। सम्पूर्णता न जाता। तत्र शब्दः यदि एकः, शब्दस्य यदि ऐक्यं स्वीक्रियते इत्युक्ते एकः एव शब्दः, अथवा शब्दः इत्यपि मास्तु, एकः एव वर्णः। पश्यन्तु, वर्णाः अनित्याः इति पक्षे किञ्चित् अस्माभिः स्मर्तव्यं। वर्णाः अनित्याः इति पक्षे प्रायः सामान्यव्यवहाररीत्या क्लेशः नास्ति। किमित्युक्ते वर्णाः अनित्याः इत्युक्ते अहमपि एकम् अकारम् उच्चारयितुं शक्नोमि, तस्मिन्नेव क्षणे कोट्यधिकजनाः अपि अ अ अ इति वक्तुं शक्नुवन्ति। यतः वर्णाः अकाराः अनित्याः, सर्वेपि अकाराः अनित्याः। यदि अनित्याः तर्हि बहवः अकाराः भवितुम् अर्हन्ति, अकाराः बहवः भवितुं न अर्हन्ति इति न वक्तुं शक्यते। एकैकोऽपि अकारः अनित्यः। यदि अनित्यः मया उच्चार्यमानः अकारः अन्यः, इतरैः कोटिजनैः उच्चार्यमानः अकारः अन्यः, इत्येवं रीत्या बहूनाम् अकाराणां सिद्धिः भवति। तत्र किं क्लेशः नास्ति, विरोधः नास्ति। परन्तु शब्दः एकः इत्युक्ते किं भवति, वर्णः एकः इत्युक्ते किं भवति, अस्मिन् क्षणे यदि अहम् अकारम् उच्चारयितुम् इच्छामि, उच्चारयामि, तर्हि सर्वेभ्यः निवेदनं कर्तव्यम्। अहम् इदानीम् अकारम् उच्चारयितुम् इच्छामि, कृपया सर्वेपि अकारं न उच्चारयन्तु। मम उच्चारण अनन्तरं, समाप्त्यनन्तरं भवन्तः आ इति वदन्तु इति स्यात्। तथा नास्ति, तथा न सम्भवति, तथा नास्त्यपि। तर्हि किं भवति, अकारः अनित्यः इत्येव किल सिद्ध्यति। व्यवहारे एकस्यैव अकारस्य नानात्वं दृश्यते, युगपत् उच्चारणविषयत्वमपि दृश्यते। तदेव किं प्रमाणं, कुत्र प्रमाणम् इत्युक्ते शब्दानां वर्णानाम् अनित्यत्वे। यदि एकस्य वर्णस्य अनित्यत्वम् अस्माभिः साध्यते, दृश्यते, तर्हि सर्वेषामपि वर्णानाम् एवमेव। एवम् एकः क्लेशः विद्यते नित्यः शब्दः इति पक्षे। किञ्च नित्यः शब्दः इति पक्षे एकः एव किं स्यात्, एकः एव अकारः स्यात्, एक एव उच्चारणीयः इति स्यात्। तर्हि ते किं कुर्युः इत्युक्ते, पश्यतु, सर्वथा व्यवहारविरुद्धं यत्किमपि मतं कोऽपि शास्त्रकारः झटिति न स्वीकुर्यात्। लोक अनुभवस्य प्रामुख्यं विद्यते, प्राधान्यं विद्यते, किं तदेव प्रत्यक्षं विद्यते। लोक अनुभवविरुद्धम् इत्युक्ते तदर्थं शब्दः, वेदः प्रमाणं स्यात्। वेदादिप्रमाणम् आधारीकृत्य एव लोकविरुद्धं किमपि स्वीकर्तुं शक्नुमः, अथवा युक्त्या लोकविरुद्धं नास्ति, परन्तु तत्सत्त्वे लौकिकप्रमाणं यदि नास्ति तर्हि युक्त्या साधयितुं शक्नुमः। यथा वा स्फोटं वयं साधयामः, लोकः न जानाति स्फोटः इति अस्ति, तद्वत् न केवलं व्याकरणस्फोटविषये, अन्यत्रापि तत्र फ़ोन् कार्यं करोति,
सुदूरे लण्डन् मध्ये कश्चन अस्ति, तेन साकम् अस्माभिः भाषणं क्रियते, पामरः अपि भाषते, भाषणं जानाति, मध्ये किं चलति इति सः न जानाति, सः न जानाति इति कृत्वा नास्ति इति न जानाति, तथापि अस्ति, तद्रीत्या स्फोटं साधयितुं वयमपि शक्नुमः। उदाहरणार्थं वदामि। इदानीं मया किञ्चित् उक्तम्, अत्र अन्यः प्रश्नः, ननु अकारादीनाम् ऐक्ये एते किं वदन्ति, तत्र शब्दानां नित्यत्वं साधनीयम्। एतावत्पर्यन्तं नित्यत्वमेव किल अस्माभिः साधितं वा, तदेव किल। अत एव सोऽयं गकारः इति व्यक्त् एकत्वप्रत्यभिज्ञापि सङ्गच्छते, प्रत्यभिज्ञा सङ्गच्छते इत्युक्ते एवम् आग्रहः अथवा एवम् अभिमानः विद्यते। कीदृश अभिमानः इत्युक्ते प्रत्यभिज्ञा कदा सङ्गच्छते, यदा व्यक्तिः एका विद्यते तदानीमेव प्रत्यभिज्ञा सङ्गच्छते इति आग्रहः, इति अभिमानः, इति विश्वासः। अत एव सोऽयं गकारः इति व्यक्त् एकत्वप्रत्यभिज्ञापि सङ्गच्छते। तदनन्तरं ननु अकारादीनाम् ऐक्ये ह्रस्वदीर्घप्लुतोदात्तादिभेदः न स्यात् इति यः अकारादीनाम् ऐक्यं सिद्धान्तयति तं प्रति पृच्छति अन्यः। यदि एकः आकारः तर्हि ह्रस्वाकारः, दीर्घाकारः, प्लुताकारः, उदात्ताकारः, अनुदात्ताकारः, स्वरिताकारः, अनुनासिकाकारः, अननुनासिकाकारः सर्वेपि भेदाः भवन्तु इत्येतादृशभेदाः न भवन्ति किल इति चेत् तदानीम् अयं वदति, अयम् इत्युक्ते शब्दनित्यत्ववादिनः एते वदन्ति व्यञ्जकध्वनिधर्माणां ह्रस्वत्वादीनामेव वर्णेषु अवभासः। एवञ्च इदानीं स्पष्टं किं वदति, व्यञ्जकः ध्वनिः एकः, वर्णः अन्यः। अस्माभिः किम् उक्तम्, अस्माकं वैयाकरणैः व्यञ्जकः कः, ध्वनिः, व्यङ्ग्यः स्फोटः इति उक्तम्। अयं तावत् व्यञ्जकः ध्वनिः, व्यङ्ग्यः अकारः वर्णः इति वदति। अवगतं वा? इदानीं वर्ण एवम् अङ्गीकर्तव्यं। मास्टर् पीस् इति एकं विद्यते, तदेव पुनः पुनः ज़ेराक्स् रूपेण स्वीकरोति। उभयोः यथा वा भेदः तद्वत् इदानीं मास्टर् पीस् समीचीनम् अस्ति, परन्तु ज़ेराक्स् समीचीनं नास्ति। तदानीं वयं किं कुर्मः, किं वदामः, तत् व्यञ्जक ज़ेराक्स् मिशिन् समीचीनं नास्ति। व्यञ्जक ज़ेराक्स् मिशिन् मध्ये यः दोषः, स एव दोषः तत्र किं ज़ेराक्स् मध्ये आगतम् इति वदामः। तद्वत् अन्यदपि वदतु, अयं तावत् कुरूपः, परन्तु फोटोशाप् मध्ये अस्य रूपम् अतीव समीचीनं जातं, कथम् अहं वा इति तस्य किं चकितः भवति अयं। किं वदामः, तव वास्तविकस्य तावत् एतत् माहात्म्यं न, अपि तु व्यञ्जकस्य फोटोशाप् विद्यते तस्यैव माहात्म्यम्। एवं तद्वत् अकारः इति एकः वर्णः नित्यः, तस्य वर्णस्य द्योतकाः एव एते ध्वनयः। एवञ्च तस्मिन् व्यङ्ग्ये अकारे वर्णे अस्माकं पश्यतु, अस्माकं तस्य च कः भेदः इत्युक्ते, वैयाकरणानाम् अस्य मतस्य च कः भेदः इति पृष्टे वैयाकरणानाम् एवम् अभिप्रायः। अहं किञ्चित् लौकिकम् उदाहरणामि। इदानीम् एकं कागदपत्रं विद्यते, पेपर् विद्यते, तत्र ज़ेराक्स् अथवा प्रिण्टौट् मिशिन् तः यदा बहिरागच्छति, प्रथम प्रिण्टौट् मध्ये भूषणसारस्य एकं पृष्ठं विद्यते, द्वितीय प्रिण्टौट् मध्ये सिनेमा नायकस्य चित्रम् आगच्छति, तृतीय प्रिण्टौट् मध्ये अस्माकं गुरोः प्रतिकृतिः तत्र भवति, चतुर्थे तावत् विनायकस्य। अस्माकं किम् एतत्
यदि कागदपत्रम् एकमेव, परन्तु कागदपत्रे ये विषयाः मुद्रिताः ते भिन्नभिन्नाः सन्ति। कथम् एतत् इति पृष्टे वयं किं वदामः, कागदपत्रे तावत् किमपि नास्ति, कागदपत्रं शुद्धं विद्यते, परन्तु तत्र प्रिण्टिङ्ग् मध्ये यः विषयः दत्तः तं विषयं तावत् प्रिण्टिङ्ग् मिशिन् तथैव मुद्रापयति। कागदपत्रं शुद्धमेव, तद्वत् अस्माकं स्फोटः निरवयवः, तत्र अकारः इकारः उकारः इति कोऽपि भेदः नास्ति। यदि व्यञ्जकः अकारः विद्यते, व्यञ्जकध्वनिः विद्यते किल, व्यञ्जकध्वनिः यदि अकाररूपः विद्यते, भेदः विद्यते, व्यञ्जकध्वनिः यदि अकाररूपः विद्यते तर्हि स्फोटे अपि अकारस्फोटः भवति। कागदपत्रं किं भूषणसारकागदपत्रं, तदनन्तरं तावत् सिनेमा नायककागदपत्रं, गुरुकागदपत्रं, गणपतिकागदपत्रम् इति वदामः। वस्तुतः कागदपत्रे किमपि नास्ति, तादृशपक्षः अस्माकम्। इदानीम् अयं पक्षः कथम् इत्युक्ते, कीदृशः इति पृष्टे इदानीं मैप्लितो इति एकं कागदपत्रं विद्यते, तद्वत् डेमी इति एकं कागदपत्रं विद्यते। डेमी इति हार्ड्बोर्ड् इति किमपि विद्यते, हार्ड्बोर्ड् वा कार्ड्बोर्ड् वा किमपि, कार्ड्बोर्ड् इति किमपि कागदपत्रं विद्यते। तद्वत् तादृशं तस्य किं नाम, என்னமோ ஒரு பேப்பர் நாம சொல்லுவோம், பசங்க கிராஃப்ட் எல்லாம் பண்ணுவாங்க கலர் கலராக, என்ன பேப்பர் அது, आर्ट् पेपर् इति किमपि कागदपत्रं विद्यते। तथा चिन्तयतु। प्रथमवारं आर्ट् पेपर् मध्ये किं भवति, प्रिण्ट्औट् चतुष्टयम् आर्ट् पेपर् मध्ये आगच्छति। प्रथम प्रिण्ट्औट् मध्ये तावत् भूषणसारस्य एकं किं पत्रं, द्वितीय आर्ट् पेपर् मध्ये तावत् चलचित्रनायकः, तृतीय आर्ट् पेपर् मध्ये तावत् किमस्ति, गुरुः, चतुर्थे तावत् गणपतिः। इदानीं तावत् एवम् एकमस्ति। अन्यत् किमस्ति इत्युक्ते हार्ड्बोर्ड् विद्यते, हार्ड्बोर्ड् वा कार्ड्बोर्ड् मध्ये प्रथम कार्ड्बोर्ड् मध्ये भूषणसारः, द्वितीय कार्ड्बोर्ड् मध्ये किमस्ति, नायकः, तृतीय कार्ड्बोर्ड् मध्ये गुरुः, चतुर्थ कार्ड्बोर्ड् मध्ये गणपतिः। अन्यत् किं, मैप्लितो पेपर् विद्यते। मैप्लितो मध्ये प्रथमे तावत् भूषणसारः, द्वितीये नायकः, तृतीये गुरुः, चतुर्थे तावत् गणपतिः इत्येवं रीत्या। इदानीं पश्यतु, प्रथम स्फोट उदाहरणापेक्षया अस्य उदाहरणस्य कः भेदः इत्युक्ते, तस्मिन् उदाहरणे कागदपत्रम् एकमेव, परन्तु व्यञ्जक मिशिन् मध्ये विषयेषु ये भेदाः ते एव भेदाः पेपर् मध्ये अपि भिन्नभिन्नाः इति तथा उक्तं। तत् किमर्थं तथा उक्तम् इत्युक्ते स्फोटः एकः एव। इदानीं तावत् एकः एव गणपतिः कार्ड्बोर्ड् मध्ये अन्यथा दृश्यते, स एव मैप्लितो मध्ये अन्यथा दृश्यते, स एव डेमी पेपर् मध्ये अन्यथा दृश्यते, स एव किम् अन्यत् किमुक्तम्, आर्ट् पेपर् मध्ये अन्यथा दृश्यते। किमर्थम् इति पृष्टे पश्यतु, एकः एव गणपतिः, एवञ्च एकः एव ह्रस्वः, स एव ह्रस्वः। यदा अकारः व्यज्यते तदानीम् अकारे ह्रस्वत्वं तत्र प्रतीयते, इकारेपि ह्रस्वत्वं प्रतीयते, उकारेपि ह्रस्वत्वं प्रतीयते, अवगतं, ऋकारेपि ह्रस्वत्वं प्रतीयते। एवञ्च अकारः, आर्ट् पेपर् सत्यभूतं,
कार्ड्बोर्ड् सत्यं, तद्वत् मैप्लितोपि सत्यं, तत्सर्वं सत्यं विद्यते। तत्र यः धर्मः सः तावत् व्यञ्जकभेदेन इति तादृश उदाहरणं। प्रथम उदाहरणे सर्वमपि पेपर् एव, सर्वमपि एकरूपमेव पेपर्। तत्र एते विषयाः भिन्नभिन्नाः सन्ति इत्युक्ते अस्मिन् प्रथमस्फोटपक्षे वर्णः अपि व्यञ्जकध्वनिनिष्ठमेव वर्णत्वं स्फोटे व्यज्यते, तन्निष्ठधर्मः विद्यते इत्युक्ते अनुनासिकत्वम् इत्येतत् सर्वं तत्र भवति इति भेदः अवगतं वा? इदानीम् अस्माकं तावत् स्फोटः निरवयवः, एतेषां तावत् स्फोटः निरवयवः इति पक्षे किं भवति? वर्णाः अनित्याः भवन्ति। अकारः इति अयं वर्णः तावत् ध्वनिधर्मः एव, अयम् अनित्यः। यदि अयम् अनित्यः इति अङ्गीकुर्युः तर्हि वेदाः अपि अनित्याः भवेयुः। अतः एते किं वदन्ति, एते अन्यथा किं वदन्ति, ध्वनिः अन्यः, ध्वनिद्वारा यः व्यज्यते सः वर्णः नित्यः इत्येवम् अङ्गीकुर्वन्ति। भेदः अवगतः वा? व्यञ्जकध्वनिधर्माणां ह्रस्वत्वादीनामेव वर्णेषु अवभासात्। स्फोटे अवभासः इत्युक्ते वैयाकरणः, वर्णे अवभासः इत्युक्ते एते। एवमेव कत्वादीनाम् अवभासोऽपि बोध्यः। तर्हि एवमस्ति, आ इति अयं वर्णः नित्यः, नित्यः अकारः, नित्यम् अकारं श्रोता कदा जानाति इति पृष्टे कश्चन आ इति वदेत्। कश्चन आ इति उक्ते एव आ इति तस्य मुखात् ध्वनिः आगतः किल, तस्मात् ध्वनेः नित्यम् अकारं सः प्रतिपद्यते। फोटो दृष्ट्वा स्वकीयमातरम् अयं स्मरति। फोटो तावत् व्यञ्जकं विद्यते, फोटो व्यञ्जकं विद्यते इति कारणात् फोटो द्वारा यां मातरं स्मरति सा माता नास्ति वा? अस्ति, कुत्रापि अस्ति लोके। तां मातरं नित्यभूतां वर्तमानां मातरं स्मरति अयं। तद्वत् यदा वर्णाः ध्वनयः उच्चार्यन्ते श्रुतेभ्यः ध्वनिभ्यः नित्यान् वर्णान् अयं स्मरति। परन्तु स्मरति इति न वक्तव्यं। स्मरति इत्युक्ते स्मृतिः इति स्यात्, जानाति इति वक्तव्यं। किमर्थं मातृविषये स्मरति इति उच्यते, वर्णविषये तावत् अनुभवः इति उच्यते? किमर्थम् इत्युक्ते तथा एव अनुभवः अस्ति। लोके यदा कश्चन आगच्छ इति वदति तदानीम् अस्माकम् अनुभवः कीदृशः अस्ति? आगच्छ इति वर्णविषयकज्ञानं मम भवति। आगच्छ, आग्, आ, इच्, च्, आ इति एतादृशवर्णान् अहं जानामि इत्येवमेव अनुभवः अस्ति। एतादृशवर्णान् अहं स्मरामि इति अनुभवः नास्ति। अतः अयम् अनुभवः, अतः अयं स्मृतिरूपः नास्ति, अपि तु अनुभवः। अवगतं वा? एवं वक्तव्यम्। एवमेव कत्वादीनाम् अवभासः अपि बोध्यः। अवगतं वा? कत्वादीनाम् अवभासः अपि इति वदति। तर्हि कत्वादीनां विषये किमर्थं वदति इति इदानीं मम न स्मर्यते। यतः अन्यथा किं भवति, कत्वं तावत् अथवा एवं भवति। पश्यामः, व्यञ्जकध्वनिधर्माणां ह्रस्वत्वादीनाम् एव वर्णेषु अवभासः, एवमेव कत्वादीनाम् अवभासोऽपि भवति। एवञ्च परमार्थतः न वर्णधर्मः ह्रस्वत्वकत्वादयः। ह्रस्वत्वविषये तावत् स्वीकर्तुम् उचितं। कत्वविषये किमर्थम् इति अहं स्मरामि, अनन्तरं वदामि। किमर्थम् इत्युक्ते आ विद्यते किल, आ इति नित्यः वर्णः विद्यते किल, तस्मिन् वर्णे अत्वधर्मः अवश्यम् अङ्गीकर्तव्यः। यद्यपि सः एकः, अतः कत्वं जातिः नास्ति, अपि तु कत्वं धर्मः, अत्वं धर्मः न तु अत्वं जातिः। तद्वदेव ककारविषये अपि स्वीकर्तव्यं। ककारः व्यक्तिः, तस्यां व्यक्तौ कत्वम् इति धर्मः अस्ति,
परन्तु कत्वम् इति जातित्वेन नाङ्गीकर्तव्यं, तत् साधु। परन्तु कत्वधर्मः अपि व्यञ्जकध्वनिना एव अवभास्यते इति तत् कथम् अङ्गीक्रियते इति मम संशयः अस्ति। पश्यामः किं अन्तर् कत्वादयः अपि, किन्तु ध्वनिधर्माः तु यत् पश्यतु, अत्र स्फोटपक्षे तत् सङ्गच्छते। स्फोटः तावत् रिक्तं कागदं विद्यते, तत्र कत्वमपि व्यङ्ग्यं, का इति व्यक्तिः अपि व्यङ्ग्या, तदुभयं तत्र मुद्र्यते। रिक्तकागदे यथा वा उट्टङ्कनं क्रियते, टैपिङ्ग् क्रियते, एकैकस्यापि तदेव समीचीनम् उदाहरणं मया बहुकालात् पूर्वम् उट्टङ्कनसमये तावत् इदानीं देवदत्त इति डि इ वि ए डि ए डि इति पृथक् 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 उट्टङ्कनं करोति। उट्टङ्कनम् एवम् अङ्गुलीनां व्यापारः एव किल, अङ्गुलिव्यापारैः तत्र तेषां बटन्स् सन्ति किल, तस्य तावत् किं तत्र वेगदानं तदेव व्यापारः, तदेव व्यञ्जकव्यापारः। तेन किं भवति, एकैकः वर्णः व्यक्तः भवति, वर्णानां व्यङ्ग्यत्वं। कुत्र व्यक्तिः स्फोटे एकरूपं विद्यते किल, तत्र एतेषाम् अभिव्यक्तिः। तदनन्तरं कागदे एते व्यक्ताः नित्याः सन्ति। मुद्रण उट्टङ्कनवेलायाम् एकैकः वर्णः तत्र उट्टङ्क्यते, उट्टङ्कन अनन्तरं तावत् तस्मिन् कागदे एतेषां वर्णानां समूहरूपेण स्थितिः भवति। उट्टङ्कनसमये एकस्मिन् क्षणे एकः एव वर्णः उट्टङ्क्यते, उट्टङ्कन अनन्तरम् अभिव्यक्तिपक्षे तावत् यत्र अभिव्यक्तिः, कुत्र अभिव्यक्तिः जाता, कागदपत्रे, तत्र एतेषां सत्ता भवति। अत एव तत्र स्फोटे तावत् घकार अकार टकार अकार विसर्गाणां स्थितिः भवितुमर्हति। अवगतं वा? वस्तुतः तत्र किं तत्र किम् अदु என்ன சொல்வாதுல இருக்கூடட்டா இதன அதுக்கு என்னது ஒன்னொன்னுக்கு என்ன பேரு கீஸ் வித்தியதே तत्र तावत् अनित्यत्वम् அது மாதிரி வச்சுக்கணும் நாம। किन्तु ध्वनिधर्माः एते किन्तु ध्वनिधर्माः एते वर्णे केवलम् आभासन्ते। अवगतम्? ननु वायवीयानां ध्वनीनां श्रोत्रेन्द्रिय अग्राह्यत्वात् कथं वर्णेषु कत्वादि धर्मावभासः அப்படின்னு கேட்குறார்। वायवीयानां ध्वनीनां श्रोत्रेन्द्रिय अग्राह्यत्वात् कथं वर्णेषु कत्वादि धर्मावभासः। अग्राह्यत्वात् इत्येव किल विद्यते। उच्यते द्विविधः शब्दः, वर्णः ध्वनिश्च। शब्दत्वम् उभयानुगतं। वर्णविशेषाः ककारादयः, ध्वनिविशेषाः शङ्खघोषादयः। ध्वन्यात्मकश्च शब्दः वायुः, स च वायौ कर्णविवरं प्राप्ते संयुक्तसमवायेन श्रोत्रेन्द्रियं संस्कृत्य तेन श्रोत्रेण गृह्यमानः कदाचित् कत्वादिधर्मरहितः शङ्खघोषादिषु केवलः गृह्यते। कदाचिच्च वर्णान् अभिव्यञ्जयन् वर्णोपश्लिष्टः एव प्रतीयते इति एकः पक्षः। अथवा नास्त्येव ध्वनीनां ग्रहणं वायवीयत्वात्, परन्तु द्रुतादि संस्कृतं श्रोत्रेन्द्रियम् इदानीं श्रोत्रेन्द्रियं कीदृशं, श्रोत्रेन्द्रियविषये अस्माभिः किम् उक्तं, श्रोत्रविषये कर्णविवरवर्ती आकाशः श्रोत्रं न स्मरति वा चुचो? कर्णविवरवर्ती आकाशः श्रोत्रं। श्रोत्रेन्द्रियं नाम किं? तत्र चक्षुरिन्द्रियम् इति वदामः, तद्वत् घ्राणेन्द्रियं, रसनेन्द्रियं, त्वगिन्द्रियम् इति वदामः। एवं श्रोत्रेन्द्रियम् इति वदामः किल। श्रोत्रेन्द्रियं किं करोति?
श्रोत्रम् इति यत् इन्द्रियं श्रोत्रम् इति यत् इन्द्रियं श्रोत्रम् इत्युक्ते एतत् सर्वं श्रोत्रं भवितुमर्हति श्रोत्रेन्द्रियं तावत् एतस्य नास्ति यत् शब्दादिकं गृह्णाति शब्दादिकं ग्रहीतुं यस्य शक्तिः विद्यते पाटवं विद्यते तदेव इन्द्रियम् इदानीं चक्षुरिन्द्रियम् इति न इदानीं घ्राणेन्द्रियं कुत्र विद्यते इत्युक्ते एतत् सर्वं घ्राणेन्द्रियम् इति वदन्ति सर्वेपि परन्तु शास्त्रकाराः तथा न घ्राणेन्द्रियं तावत् उपरि अस्ति इति वदन्ति नासिका विद्यते किल तस्य अन्तः उपरि प्रायः अस्मिन् स्थाने भवति इति वदन्ति किं कारणम् इत्युक्ते पश्यतु इदानीम् एकं पदार्थं कदाचित् सर्वदा न एकं पदार्थम् आदाय अस्य गन्धः कीदृशः इति पृच्छति अयं तावत् अत्र संस्थाप्य नासिकायाम् अग्रे संस्थाप्य इत्येवम् अन्तः गृह्णाति एवम् आघ्राय आम् इदं तावत् सुगन्धः अयं दुर्गन्धः अयं पुष्पगन्धः अयं किमर्थं तावत्पर्यन्तं स्वीकरोति इत्युक्ते बहिः विद्यमानं गन्धं तावत्पर्यन्तं स्वप्रयत्नेन स्वीकृत्य अन्तः घ्राणेन्द्रियं विद्यते किल तेन सह तं पदार्थं योजयति एवञ्च तदेव इन्द्रियम् तस्यैव इन्द्रियस्य अनेन साकं किं सन्निकर्षे जाते तद् इन्द्रियं वदति अयं तावत् सुगन्धः दुर्गन्धः इत्येव वदन्ति एवञ्च तत्र चक्षुः समीचीनम् अस्ति परन्तु न द्रष्टुं पारयति तर्हि तत्र किम् अस्ति चक्षुरिन्द्रियं नास्ति वदामः अवगतं वा एवञ्च तादृशग्रहणसामर्थ्यविशिष्टमेव किमित्युच्यते इन्द्रियमित्युच्यते एकवारं तार्किकग्रन्थान् दृष्ट्वा मह्यं वद एवमस्ति तद्वत् श्रोत्रेन्द्रियं नाम किम् इति पृष्टे एते तार्किकाः किं वदन्ति आकाशः विद्यते किल आकाशेन साकं समवायसम्बन्धेन विद्यते शब्दः आकाशः तावत् भूतं विद्यते शब्दः इति तस्य गुणः गुणगुणिनो समवायः इति शब्दरूपः गुणः आकाशेन साकं समवेतं विद्यते आकाशः सर्वत्र विद्यते चक्षुषि अपि आकाशः विद्यते नासिकायाम् अपि अन्तः आकाशः विद्यते वक्त्रेपि आकाशः सर्वत्र आकाशः तद्वत् आकाशः श्रोत्रस्य अन्तः अपि आकाशः विद्यते सः आकाशः यदा कर्णविवरम् इति विद्यते किल अन्तः तत्र एकं वर्तुलाकारेण अन्तः किमपि अस्ति अन्तः बहिः नास्ति अन्तः विद्यते तन्मध्ये यः आकाशः विद्यते तस्य आकाशस्य श्रोत्रेन्द्रियम् इति नाम एकः एव पदार्थः कदाचित् यदा कुत्रचित् विद्यते तदानीं तस्य विशेषधर्मः कश्चन आगच्छति पश्यतु एकः एव वायुः इति अस्माकं मुखात् यदा बहिः आगच्छति तदानीं ध्वनिः नागच्छति परन्तु नागस्वरः इति एकं वाद्यं विद्यते स एव वायुः तद्यन्त्रद्वारा अन्तः गत्वा यदा बहिः निर्गच्छति तदानीं विविधाः ध्वनयः आगच्छन्ति तर्हि एक एव पदार्थः यदा अन्येन पदार्थेन साकं युक्ताः भवन्ति तदानीं विशेषधर्मः तत्र अस्माभिः दृश्यते तद्वत् एकः एव आकाशः यदा कर्णविवरं विद्यते तस्य अन्तः वर्तते तदानीं तस्य आकाशस्य किमिति नाम श्रोत्रेन्द्रियम् इति नाम कर्णविवरवर्ति वर्त्याकाशः वर्ती आकाशः वर्त्याकाश समासः श्रोत्रम् इति विद्यते अवगतं वा श्रोत्रमिति कस्य नाम इत्युक्ते श्रोत्रं नाम आकाशः एव श्रोत्रम् आकाशः यदा तत्र विद्यते तदानीं श्रोत्रमिति नाम एवञ्च श्रोत्ररूपस्य आकाशस्य गुणः कः शब्दः भवतु इदानीं ध्वनिः इति वयं वदामः किल
ध्वनिः कस्मात् आगच्छति इति पृष्टे ध्वनिः तावत् वायोः धर्मः। यतः वायुः यदा कस्मिंश्चित् स्थाने वेगेन सम्बध्यते वायुः तदानीं किं भवति ध्वनिः आगच्छति। सः द्विविधः संयोगः संयोगजः विभागजः इत्येव आगच्छति किल। करतलयोः संयोगेन ध्वनिः आगच्छति। वेणुः विद्यते तस्य भेदनेन ध्वनिः आगच्छति। एवञ्च वियोगात् कदाचित् ध्वनिः भेर्यां तावत् दण्डसंयोगेन ध्वनिः आगच्छति। एवञ्च विभागजः ध्वनिः संयोगजः ध्वनिः इति वदामः। तर्हि इदानीं ध्वनिधर्माः इति उच्यन्ते किल। ध्वनिधर्माः के ह्रस्वत्वं कः ध्वनिधर्मः, दीर्घत्वं ध्वनिधर्मः। ध्वनिधर्माः एव अकाररूपे वर्णे अभिव्यज्यन्ते अवभासन्ते इति उक्तं त्वया। ध्वनिः तावत् वायवीयः। वायवीयस्य ध्वनेः आकाशे वर्णे आकाशगुणे, आकाशगुणः कः शब्दः, तत्र कथं वा वायुधर्मस्य तत्र कथं वा अवभासः इति पृच्छति। अवगतं? प्रश्नः एवमस्ति। पश्यतु, ननु वायवीयानां ध्वनीनाम् एते ध्वनयः के इदानीम् उक्ताः ध्वनयः? ह्रस्वत्वं, दीर्घत्वं, प्लुतत्वम्, अनुनासिकत्वम् इति एते सर्वेपि ध्वनिधर्माः। कुत्र निष्ठाः? व्यञ्जकनिष्ठाः, व्यञ्जकध्वनिनिष्ठाः। एते कीदृशाः? एते सर्वेपि वायवीयाः। वायवीयानां ध्वनीनां श्रोत्रेन्द्रिय अग्राह्यत्वात्। श्रोत्रेन्द्रियं कीदृशम्? आकाशः। आकाशः किं करोति? स्वकीयं गुणमेव सः स्वीकरोति। आकाशस्य स्वकीयः गुणः कः? शब्दः। शब्दमेव स्वीकर्तुं सः शक्नोति। ध्वनिः अत्र त्वया प्रोक्तः ध्वनिः तावत् कः इत्युक्ते सः वायवीयः। एतेन किं ज्ञायते? शब्दः अन्यः, ध्वनिः अन्यः इति एवं मतं विद्यते इति। अस्माकं व्यवहारे कथमस्ति? ध्वनिः शब्दः इति एतदुभयं समानमित्येवमेव अस्माकं व्यवहारे अस्ति। एवञ्च प्रष्टुः आशयः, प्रष्टुः सिद्धान्तः एवमस्ति इति ज्ञातुं शक्नुमः। अवगतं वा? श्रोत्रेन्द्रिय अग्राह्यत्वात्। पश्यतु, सर्वाण्यपि इन्द्रियाणि तत्तद्भूताकाराणि एव। श्रोत्रेन्द्रियम् आकाशरूपभूतरूपम्, आकाशभूतरूपं विद्यते श्रोत्रेन्द्रियं। चक्षुः विद्यते किल, तत्र तैजसं तत्। एवं पृथक् पृथक् भेदः अस्ति। इदानीम् अस्माकं रसना विद्यते, तत्तावत् किं तत्र जलस्य एव जलः अप् इति आपः इति एकं भूतं विद्यते किल। तेन भूतेन पञ्चभूतानि सन्ति किल, तेन भूतेन सम्बद्धं विद्यते किं तत् रसनेन्द्रियम्। एतेन किं भवति? तानि भूतानि स्वकीयगुणान् एव ते स्वीकुर्युः, ते सङ्गृह्णीयुः। तर्हि आकाशः, श्रोत्रेन्द्रियं किम्? आकाशः। सः किं कर्तुं प्रभवति? स्वकीयगुणं शब्दमेव सः स्वीकरोति। अवगतं वा? ध्वनिः तावत् वायवीयः गुणः। तं गुणं कथं वा आकाशः स्वीकुर्यात् इति पृच्छति। ध्वनीनां श्रोत्रेन्द्रिय अग्राह्यत्वात् कथं वर्णेषु कत्वादिधर्मावभासः। एवञ्च अयं किं वदति? वर्णाः नाम तत्र व्यङ्ग्यवर्णाः इव சொல்லும்போது शब्दம் இந்த வேர்டிங்ஸை எந்த பரமாக யூஸ் பண்ணுறான்னு வர்ண சப்தத்தை நீ துவனி பரமாக யூஸ் பண்ணுறியா இல்லை சப்த பரமாக யூஸ் பண்ணுறியான்னு சப்தமே அப்படி தான். சப்தான்ற சப்தத்தை நீ துவனின்னு மீன் பண்ணுறியா அப்படின்றது கொஞ்சம் அலர்ட்டாக இருக்கணும். நாம் அங்கங்கே இடத்துக்கு தகுந்த மாதிரி ஓஹோ இதை தான் சொல்கிறார் போல இருக்குன்னு கொஞ்சம் நாம் சமாளிச்சுக்கணும். அதுதான் என்னது வக்திரு தாத்பர்யானுரோதேன அர்த்த நிச்சயன்றது இதுதான்.
ஒரு சப்தம் அநேகார்த்தகமாக இருக்கும்பொழுது இல்லைடா இங்கே எதை தான்டா சொல்ல வரான் அப்படின்னு தீர்மானம் பண்ணிட்டு அந்த சப்தத்துக்கு அதுதான் அர்த்தம்னு தீர்மானம் பண்ணுறது. புரியுதா? இப்போ முதல்ல நீ அவன் என்ன சொல்ல வரான்ற அர்த்தத்தை தீர்மானம் பண்ணிவிட்டு அதுக்கப்புறம் அந்த சப்தத்துக்கு இதுதான் அர்த்தம்னு முதல்ல தீர்மானம் பண்ணுறது ஜென்ரலாக தீர்மானம். அநேகமாக அவன் இந்த பாயிண்ட்டுக்கு தான் வரான், இந்த ஏரியாவை தான் சொல்ல வரான் அப்படின்னு ஜென்ரலாக தீர்மானம் பண்ணுறது தாத்பர்யார்த்த நிர்ணய. அது ஆனதுக்கப்புறம் தஸ்மின் ஏவ தஸ்ய சப்தஸ்ய தாத்பரியம் வித்தியதே. அதான் அந்த ஏரியாவை ஃபிக்ஸ் பண்ணிக்கிறது. கேட்டோன்னா அவன் துவனீனாம் ஸ்ரோத்ரேந்திரிய அக்ராஹ்யத்வாத் கதம் வர்ணேஷு என்னது கத்வாதி தர்மாவபாசா एवञ्च कत्वादि धर्माः कस्य गुणाः ध्वनिगुणाः इत्युक्ते वायवीयाः ध्वनयः இந்த தர்மம் போய் அங்கே எப்போ அவபாசிக்கும்னு கேட்குறாரு. சரியா? அதாவது ध्वनिः तावत् वायवीयः, कत्वं तावत् किन्निष्ठं वायवीयध्वनिनिष्ठं. वायवीयध्वनिनिष्ठस्य धर्मस्य कथं वा श्रोत्रेन्द्रियग्राह्ये गुणे कथं वा அவபாசா. ஒரு தர்மம் ஒரு இடத்த விட்டு இன்னொரு இடத்துக்கு போகாதரான்னு கேட்குறாங்க. உச்சத்தே உடனே சொல்ல ஆரம்பிக்கிறார். த்விவிதா சப்தா வர்ணா துவனிஷ்சன்றார். சப்தா இது நாம் சொல்கிறோம் இல்லையா, லோகத்தில் சொல்கிற சப்தம் ரெண்டு, வர்ணரூபமான சப்தம், துவனிரூபமான சப்தம். வர்ணரூபா சப்தா தாவத் வர்ணரூபம் சப்தம் ஸ்ரோத்ரேந்திரியம் ஸ்வதः एव गृह्णाति. किं कारणं? सः वर्णः आकाशस्य गुणः. ध्वनिः विद्यते किल, अयं तावत् कथम् अयं वायोः गुणः. परन्तु लोके शब्दः इति शब्दः वर्णपरतया अपि प्रयुज्यते, ध्वनिपरतया अपि प्रयुज्यते. அவகதம் வா? அவன் என்ன சொல்கிறானோ அதே ரீதியில் போகணுண்டா ஃபஸ்ட்டு. அப்போ தான் அவன் சொல்கிறத புரிஞ்சிக்க முடியும். ஆக்ஷேபம் அப்புறமா போகணும். द्विविधः शब्दः वर्णः ध्वनिश्च. शब्दत्वम् उभयानुगतं. शब्दत्वं कुत्र विद्यते? श्रोत्रेन्द्रिय अथवा आकाशगुणः इति यः प्रसिद्धः तस्मिन्नपि शब्दत्वं विद्यते. वायोः गुणः वायुजातः, वायोः गुणः इति मास्तु, तत्र वायोः गुणः न वायुग्राह्यम् इति न स्पर्शं मट्टुं न वरुम्. परन्तु वायुजन्यत्वेन यः ध्वनिः विद्यते तत्रापि किमस्ति? शब्दत्वं विद्यते. புரிஞ்சுதா? வர்ணவிசேஷாக ககாராதயः, ध्वनिविशेषाः शङ्खघोषादयः अंटां. அதில் சொன்னால் तत्र वर्णाः, परन्तु लोके मया न बुध्यते. तत्र किं शब्दशब्दः तावत् आकाशस्य यः गुणः, आकाशस्य यः गुणः सः तावत् वर्णरूपः, सोऽपि शब्दः. वायुजातः यः विद्यते ध्वनिः सोऽपि शब्दः. इत्युक्ते उभयत्र कः भेदः इत्युक्ते अयं वदति अहं वदामि इत्युक्ते शब्दः इति यः उच्यते, नो शब्दः उभयत्र समानः. तन्न वर्णः इति यः उच्यते सः कथं स्यात् लोके इत्युक्ते ककारादिरूपः एव. अ वर्णः, आ वर्णः, क वर्णः, क वर्णः, ख वर्णः, एते सर्वेपि वर्णाः. इदानीं शङ्खध्वनिः श्रूयते, सः तावत् ध्वनिः. एवञ्च वर्णाः इत्युक्ते तत्र अव्यक्ते शब्दे इति वदामः किल. अव्यक्तशब्दाः तावत् ध्वनयः, व्यक्तशब्दाः तावत् वर्णाः. वर्णानाम् अपि शब्दः इति नाम, ध्वनीनामपि शब्दः इति नाम. एवञ्च वर्णरूपध्वनयः, वर्णरूपशब्दाः सन्ति किल, ते तावत् आकाशगुणाः. अतः श्रोत्रेन्द्रियस्य तेन साकं कः सम्बन्धः इत्युक्ते समवायसम्बन्धः. अवगतं वा? वर्णविशेषाः ककारादयः, ध्वनिविशेषाः शङ्खघोषादयः. पश्यतु, वर्णविशेषाः इत्युक्ते एकः वर्णः नास्ति, अनेके वर्णाः सन्ति. इत्युक्ते अ
अ इति एकः वर्णः, आ इति एकः एव, आ इति अनेके वर्णाः न, अपि तु अत्वधर्मविशिष्टः अकारः एक एव, इत्वधर्मविशिष्टः अकारः एकः एव, उत्वधर्मविशिष्टः उत्वजातिः इति न वक्तव्यम्, उत्वधर्मविशिष्टः। परन्तु एवं रीत्या तत्तदत्वादिविशिष्टवर्णाः अनेके सन्ति, सामान्यतया वर्णत्वविशिष्टाः वर्णाः अनेके सन्ति, तत्तद्वर्णत्वविशिष्टवर्णाः तावत् एकः एव. சாமான்யமாக வர்ணத்துவம்னு வாங்கிண்டா 51 வர்ணமோ இல்லை அந்தந்த சாஸ்திரத்தில் அந்தந்த தந்திரத்தில் ஒரு சில கேச்சன தாவத்து ஏகபஞ்சாஷத் வர்ணாः इति केषांचित् अभिप्रायः, 50 वर्णाः इति केषांचित् अभिप्रायः, 49 एकोनपञ्चाशद्वर्णाः इति केषांचित् अभिप्रायः, तत्र 48 इल्या 48 वर्णाः इति इत्युक्ते अत्र पश्यतु, एवं बहवः भेदाः सन्ति. सामान्यतया वर्णत्वावच्छिन्नाः इत्युक्ते वर्णाः 51, 50, 49, 48 इति भवति. तत्तद्वर्णत्व इत्युक्ते अत्व अवच्छिन्नः वर्णः इत्युक्ते एकः एव इत्येवं रीत्या. आत्वावच्छिन्नः इति न वक्तव्यं, यतः आत्वं तावत् ध्वनिधर्मः सः वर्णे अभिव्यज्यते. अयं पक्षः अस्मिन् ग्रन्थे एवं पक्षः अस्ति. आत्वजातिः नास्ति इति वदेयुः. अत्रापि किम्, अत्रापि कः पक्षः, आत्वं विद्यते आत्वं जातिः नास्ति इति वदति. अवगतं वा? एवञ्च अत्वधर्मविशिष्टः वर्णः एकः, तत्र आत्वादयः तावत् अवभासन्ते. आत्वं दीर्घप्लुतत्वम् एतत् सर्वं तावत् अवभासन्ते इति एवम्. अवगतं? किमर्थं भेदशब्दः प्रयुक्तः इत्युक्ते पश्यतु, शङ्खं धुमाति तदानीमपि ध्वनिः अस्ति, तत्र भेरीं घोषयति तदानीमपि ताडयति तदानीमपि ध्वनिः आगच्छति. अयं ध्वनिः अन्यः, सः ध्वनिः अन्यः, अतः ध्वनिविशेषाः इति उक्तम्. अवगतं वा? पश्यतु, ध्वनित्वावच्छिन्नत्वेन रूपेण सर्वेपि ध्वनयः, परन्तु भेरीध्वनित्वावच्छिन्नत्वरूपेण भेरीध्वनिः तावत् एकः एव. ध्वनिविशेषाः शङ्खघोषादयः. ध्वन्यात्मकश्च शब्दः वायुः. ध्वन्यात्मकः शब्दः वायुः. वायुः इत्युक्ते वायवीयः इति वक्तव्यं, वायुः नास्ति, वायवीयः इत्युक्ते वायोः जातः इति मम अभिप्रायः. यदि कोऽपि दोषः तर्हि कालान्तरे तस्य तत् परिष्कुर्मः. स च वायौ कर्णविवरं प्राप्ते. स च वायौ इत्युक्ते वायवीये ध्वन्यात्मके शब्दे कर्णविवरं प्राप्ते सति तदानीं श्रोत्रेन्द्रियं किं भवति, वेरेदो अन्यत् ஏஜென்ட், புது ஏஜென்ட் ஏதோ வந்திருக்காளே, நம்ம ஆள் இல்லை போல, अस्मदीयः नास्ति, अस्मदीयः शब्दः तावत् वर्णात्मकः, अयं शब्दः तावत् वायवीयः इति किञ्चित्. स च वायो कर्णविवरं प्राप्ते सति, वायो कर्णविवरं प्राप्ते सति संयुक्तसमवायेन. इदानीं पश्यतु, तदानीं श्रोत्रेन्द्रियस्य स्वकीयवर्णात्मकशब्देन साकं समवायसम्बन्धः विद्यते. परन्तु इदानीं कः आगतः, वायुः आगतः. कः आगतः? वायुः एव आगतः. वायुना साकं श्रोत्रेन्द्रियस्य, श्रोत्रेन्द्रियं किं रूपम्? आकाशरूपम्. आकाशरूपस्य श्रोत्रेन्द्रियस्य संयोगसम्बन्धः, न तु समवायसम्बन्धः. एवञ्च श्रोत्रेन्द्रियेण साकं संयुक्तः अस्ति वायुः. तेन वायुना समवेतः विद्यते तद्गतः ध्वनिरूपः शब्दः. एवञ्च श्रोत्रेन्द्रियस्य वायुना साकं संयोगसम्बन्धः वायोः स्वगतवायवीयध्वनिना साकं ध्वनिरूपेण शब्देन साकं
समवायसम्बन्धः एवञ्च संयुक्तः वायुः तेन समवायः तस्य अस्ति इति विद्यते संयुक्तसमवायसम्बन्धेन अयम् इत्युक्ते इदं श्रोत्रेन्द्रियं किं करोति ध्वनिं तावत् गृह्णाति संयुक्तसमवायेन श्रोत्रेन्द्रियं संस्कृत्य इत्युक्ते अन्यथा वदतु स च इदानीं स च इति विद्यते किल स च ध्वनिः इति स्वीकरोतु स च एतत् सर्वं समानमेव एतत् सर्वं ओय् स च इत्युक्ते ध्वनिः किन्निष्ठः वायवीयध्वनिरूपः शब्दः सः किं करोति कुत्र अस्ति सः वायौ अस्ति वायौ केन सम्बन्धेन अस्ति समवायसम्बन्धेन अस्ति एवञ्च यदा वायुः श्रोत्रेन्द्रियं प्राप्नोति तदानीं तेन साकं समवेतः वायवीयः ध्वन्यात्मकः शब्दोपि तत्र गच्छति वायोः श्रोत्रेन्द्रियेण साकं कः सम्बन्धः वायोः श्रोत्रेन्द्रियेण साकं संयोगसम्बन्धः एवञ्च अत्र कथं सम्बन्धः समवेतसंयोगसम्बन्धः इति वक्तव्यम् इत्युक्ते इत्युक्ते वदामि अहं ध्वन्यात्मकस्य शब्दस्य वायुना साकं समवायसम्बन्धः एवञ्च ध्वन्यात्मकशब्देन साकं समवेतः विद्यते वायुः तस्य वायोः श्रोत्रेन्द्रियेण साकं संयोगसम्बन्धः एवञ्च किं वक्तव्यं समवेतसंयोगसम्बन्धेन इति वक्तव्यं परन्तु तादृशप्रयोगः नास्ति अतः ततः आगच्छतु इत्युक्ते श्रोत्रेन्द्रियस्य वायुना साकं संयोगसम्बन्धः अस्य समवायसम्बन्धः एवञ्च संयुक्तसमवायसम्बन्धेन श्रोत्रेन्द्रियं संस्कृत्य तेन श्रोत्रेण गृह्यमाणः तेन श्रोत्रेण कः गृह्यते अयं ध्वन्यात्मकः शब्दः द्वारं किं वायुः द्वारं गृह्यमानः कदाचित् कत्वधर्मरहितः शङ्खघोषादिषु केवलः गृह्यते शङ्खघोषादिषु किं विद्यते केवलः गृह्यते इत्युक्ते अव्यक्ततया इत्युक्ते भं भं भम् इत्युक्ते तत्र वस्तुतः भंकारः एव अस्ति इति कोऽपि न जानाति कश्चन भं भम् इति वदति कश्चन यं यम् इति वदति सर्वस्यापि भम् इत्येव अस्ति वा न अतः केवलं घोषः अतः कदाचित् सः कथं गृह्यते सः इत्युक्ते वायवीयः इत्युक्ते एवं पश्यतु इदानीं शङ्खात् कश्चन ध्वनिः आगच्छति सोऽपि शब्दः अस्माकं मुखात् ध्वनिः आगच्छति अयमपि शब्दः शङ्खात् यः ध्वनिः आगच्छति सोऽपि वायवीयः अस्माकं मुखात् यः ध्वनिः आगच्छति सोऽपि वायवीयः एतदुभयं वायवीयमेव यदा वा संयुक्तसमवायेन अयं गृह्यते इत्युक्तः उभयविधध्वनिः शङ्खघोषादिरूपः अपि ध्वनिः गृह्यते मुखात् बहिरागतः अपि वायवीयः ध्वनिः गृह्यते शङ्खादिभ्यः यदा आगतः तदानीं सः कत्वादिरहितः गृह्यते गुं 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 गुम् इत्येव श्रूयते कदाचित् मुखात् यदा आगतः तत् कं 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 कम् इति गृह्यते तत्र कत्वादिधर्मविशिष्टत्वेन गृह्यते कदाचित् कत्वादिधर्मरहितत्वेन गृह्यते स च वायौ कर्णविवरं प्राप्ते संयुक्तसमवायेन श्रोत्रेन्द्रियं संस्कृत्य तेन श्रोत्रेण गृह्यमानः सन् कदाचित् कत्वादिधर्मरहितः शङ्खघोषादिषु केवलः गृह्यते कदाचित् इत्युक्ते पश्यतु इदानीं तावत् शब्दः इति एकः अस्ति किल सः कुत्र अस्ति श्रोत्रेन्द्रियेण साकं समवेतः अस्ति शब्दः इदानीं श्रोत्रेन्द्रियेण साकं समवेतः शब्दः अस्ति सः अन्यः तं शब्दं त्यजतु श्रोत्रेन्द्रियं केन सम्बद्धं विद्यते वायुना सम्बद्धं विद्यते वायौ समवेतं किं विद्यते कत्वादिध्वनयः कत्वादिविशिष्टध्वनयः तावत् समवेताः सन्ति एवञ्च अयं कत्वादिविशिष्टः ध्वनिः वायुद्वारा श्रोत्रेन्द्रिये संस्कारं तावत् जनयन्ति
स च संस्कारः कुत्र प्रतिभासते इत्युक्ते श्रोत्रेन्द्रियेण साकं समवेतः यः शब्दः विद्यते तत्र प्रतिभासते तदानीम् अस्माकं तत्र अत्वधर्मविशिष्टः अकारः ह्रस्वत्वधर्मविशिष्टः अकारः इत्येवम् अस्माकं प्रतीतिः भवति इति एवं प्रक्रियां कल्पयन्ति अवगतम् कदाचित् वर्णान् अभिव्यञ्जयन् वर्णोपसृष्टः एव प्रतीयते इत्युक्ते वर्णः कः शब्दः इत्युक्ते वर्णरूपः शब्दः तत्र पश्यतु यदा भेरी ध्वनिं शृणोति तदानीं भेरी ध्वनिं शृणोमि इति अस्माकम् अनुभवः विद्यते यदा तावत् अकारं शृणोति अकारं शृणोमि इत्येव प्रतीतिः भवति अकारध्वनिम् अकारस्य व्यञ्जकं ध्वनिं शृणोमि इति प्रतीतिः न भवति कश्चन भेदः विद्यते शङ्खध्वनि श्रवणवेलायां शङ्खध्वनिं शृणोमि इति अनुभवः अकारश्रवणवेलायाम् अकारध्वनिं शृणोमि इति न अकारं शृणोमि इत्युक्ते सः वदति इदानीमपि ह्रस्वत्वं विद्यते किल तच्च ह्रस्वत्वं कुत्र विद्यते वायवीयध्वनौ एव ह्रस्वत्वं विद्यते तादृश ह्रस्वत्वविशिष्टः यः ध्वनिः सः ध्वनिः वायुना साकं समवेतः विद्यते वायुः श्रोत्रेन्द्रियेण साकं संयुक्तः विद्यते स्वसमवेतस्य श्रोत्रेन्द्रियेण साकं यः संयोगसम्बन्धः तादृशसंयोगसम्बन्धेन सम्बद्धः अयम् इत्युक्ते तत्र कत्वादिधर्मविशिष्टध्वनिः तावत् पृथक् शङ्खघोषादिविषये यथा वा पृथक् अवभासते तद्वत् पृथक् नावभासते तेन श्रोत्रेन्द्रियेण साकं यः वर्णरूपः शब्दः समवेतः विद्यते तेन उपसृष्टः सन् इत्युक्ते पृथक् तावत् शङ्खघोषे पृथक् शङ्खघोषं शृणोमि शङ्खघोषरूपं ध्वन्यात्मकं शब्दं शृणोमि वेणु नादरूपं ध्वन्यात्मकं शब्दं शृणोमि भेरी घोषरूपं ध्वन्यात्मकं शब्दं शृणोमि इति पृथक् भवति तदानीं वर्णरूपशब्दस्य अनुभवः नास्ति परन्तु यदा कत्वादिरूपेण अनुभवः तदानीं तावत् पृथक् अहं ध्वनिमपि शृणोमि एतैः ध्वनिभिः अवभासमानम् अकारमपि शृणोमि इति न एते ध्वनयः कुत्र संश्लिष्टाः भवन्ति इत्युक्ते वर्णे संश्लिष्टाः भवन्ति एवं च अकारध्वनिम् इत्येवं रूपं वर्णात्मकं शब्दं शृणोमि किं वर्णात्मकं शब्दं ध्वन्यात्मकं शब्दम् इति न वस्तुतः वर्णात्मकशब्दे अयं ध्वनिः अपि उपसृष्टः भवति अस्य उपसृष्टत्वादेव हेतोः सः ह्रस्व अवर्णः इत्येवं गृह्यते इति वदति சொன்னதை அப்படியே ஒத்துக்கணும் இதெல்லாம் சாஸ்திரக்காரர்களோட தான்டா இவள் வந்து யுக்தியாக பிரதிபாதனம் பண்ணும்பொழுது இது மாதிரிலாம் நிறைய சொல்லுவாள் அது அப்படி எல்லா சாஸ்திரக்காரர்களும் இது மாதிரி சொல்லுவாள் இதை வந்து புத்தியினால் அப்படியே வாங்கிட்டு போயிடணுமே தவிர இதை தவிர வேறு பிரக்கிரியையில் இதை நீ ஸ்தாபனம் பண்ணணுன்னா கஷ்டமாக இருக்கும் சாஸ்திர சைலிக்காக சொன்ன சாஸ்திரத்தை தப்புன்னு சொல்ல வரல எல்லா சாஸ்திரக்காரர்களுக்கும் இது மாதிரி ஒரு பிரக்கிரியை உண்டுடா சாஸ்திரக்காரர்கள் அதாவது படிக்கும்போது சுவாரஸ்யமாக இருக்கும் ஒன்று மட்டும் நான் சொல்லுவேன் அந்த காலத்தில் அவள் சோம்பேறியாக தூங்கலை ஏதோ நிறைய யோசிச்சு இதெல்லாம் வாதம் பண்ணி எழுதி வச்சுருக்கா அது வந்து பெரிய விஷயம் கதாச்சிச்ச வர்ணான் ஆனால் இது வந்து இன்றைக்கி இருக்கக்கூடிய மாடர்னில் இந்த திங்கிங் ப்ராசஸ் இருக்குது பார் இந்த ப்ராசஸ் இன்றைக்கி இது எவ்வளோ போயிட்டே இருக்காளா அவள் போயிட்டே இருக்காளா அது இமேஜினேஷன் சொல்கிறியோ ஏதோ நீ சொல்கிறோம் அது அதனால தான் அவளாம் அப்படி கரெக்டாக அவளெல்லாம் கிரகிக்க முடியாது அதான் விஷயம் அதே மாதிரி அந்த யுக்தி என்னென்ன யுக்தி எங்கெங்கே கையாளலாம் இது வந்து நீங்கள் கற்றுக்கணுன்னா சாஸ்திரம் படித்தா தான் உண்டு அந்த சாஸ்திரம் படித்தா தான் உண்டு கதாச்சித்த வர்ணான் அபிவ்யஞ்சயன் வர்ண உபஸ்ருஷ்டா ஏவ பிரதீயத்தே கஹ
कः प्रतीयते ध्वनिः वायवीयः ध्वन्यात्मकः शब्दः केन उपसृष्टः वर्णोपसृष्टः इत्युक्ते वर्णात्मकशब्देन साकम् उपसृष्टः சேர்ந்து அது வந்து சொல்ல போதாடா அது வந்து நான் இப்படி தான் சேர்ந்தேன்னு சொல்ல போதா அது சாஸ்திரத்தில் சாதிக்கக்கூடிய முறை அது இதில் ஏதாவது தப்பு இருந்தால் நீ சொல்லு அப்போ ஒருத்தன் கண்டிச்சுக்கலாம் அथवा இது ஒரு பட்சம் अथवा नास्त्येव ध्वनीनां ग्रहणं वायवीयत्वात् அப்புறம் சொல்லலாம் நீ வந்து இப்படி ஏன்டா இவ்வளோ சிரமப்படுறோம் துவனியை நாம் கிரகிக்கிறதே இல்லை துவனி வாயவீயம் வாயவீயத்தை வந்து எது கிரகிக்காது संयुक्त वस्तुतः इन्द्रियं किं करोति इत्युक्ते समवायसम्बन्धि समवेतमेव पदार्थं गृह्णाति इन्द्रियस्य अयं स्वभावः समवेतपदार्थग्रहणे एव समर्थम इन्द्रियम அப்போ இது சமவேதம் கிடையாது துவனி எப்படி संयुक्त சமவேதம் அது ஆனால் அதை வேண்டாம் விட்டுற அந்த பட்சமே வேண்டாம் अथवा नास्त्येव ध्वनीनां ग्रहणं वायवीयत्वात् परन्तु द्रुतादि संस्कृतं श्रोत्रेन्द्रियम् एकस्मिन् अपि गकारादौ संस्कारानुगुणेन भेदप्रत्ययं जनयति यथैव हि गत्वादि जात् नाளைக்கு பார்க்கலாமா ஸ்ரீ குருभ्यो நமः